प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। तिबेतन् आत्मीय आचार्यस्य दलैलामा महोदयस्य नवतिपूर्तिः समीचीनरीत्या आघोषितवन्तः। अतीतरविवारे एव आघोषोत्सवः अजायत। स्वस्य अनन्तरगामी कः भवेत् इति चर्चावेलायां शनिवासरे 34 वर्षपर्यन्तं स्वस्य जीवितकालपरिधिरस्तीति सः प्रास्तौत्। तिबेतन् बुद्धमतस्य 14 दलैलामा महाशयस्य पूर्वाश्रम नाम टेन्सिन् ग्लास्तो इत्यासीत्। केन्द्र रेल्वे संघस्य अनुमतिं लब्धस्य 137 उपरिमार्गानां मध्ये 20 संख्यानाम् अधः कर्मपुरोगतिः दृश्यते। 10 वर्षात् पूर्वम् अपि अनुमतिं लब्धानाम् उपरिमार्गाणां कर्माणि स्थगितानि सन्ति। पद्धत्याः रूपरेखा निर्माणं भूमिसम्पादनं च केरळसर्वकारस्य दायित्वमस्ति। धन्यवादः।